श्री आदित्यकवचम्। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्गबीजं ऋणशक्तिः सोमकीलकं श्री आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। जपाकुसुम संकाशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरतवाहं तु मेरुं चैव प्रदक्षिणां देवासुरैर्वरेवन्ध्यं घृणिभिः परिसेवितां ध्यायेत् पठे सुवर्णाम्भं च सूर्यश्रीकवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रैः कंठं पातु विभावसुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः करावब्जिकरः पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जहंगे मैं पातु मार्तंडो गुल्फो पातु द्विसाम्पतिः पादो दिनमणिः पातु पातु मित्रो खलिं वपुः आदित्य कवचं पुण्यं भेद्यं वज्रशनिभ्रमा सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्ये पदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् आदित्यमण्डलं स्तुतिः अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षे समाकीर्णं कदम्बकुसुमप्रियम् अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्गबीजं ऋणशक्तिः सोमकीलकं श्री आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। जपाकुसुम संकाशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरतवाहं तु मेरुं चैव प्रदक्षिणां देवासुरैर्वरेवन्ध्यं घृणिभिः परिसेवितां ध्यायेत् पठे सुवर्णाम्भं च सूर्यश्रीकवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रैः कंठं पातु विभावसुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः करावब्जिकरः पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जहंगे मैं पातु मार्तंडो गुल्फो पातु द्विसाम्पतिः पादो दिनमणिः पातु पातु मित्रो खलिं वपुः आदित्य कवचं पुण्यं भेद्यं वज्रशनिभ्रमा सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्ये पदवीं लभेत्
अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् आदित्यमण्डलं स्तुतिः अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षे समाकीर्णं कदम्बकुसुमप्रियम् अस्य श्रीयादित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्गबीजं ऋणशक्तिः सोमकीलकं श्री आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरतवाहं तु मेरुं चैव प्रदक्षिणां देवासुरैर्वरेवन्ध्यं घृणीभिः परिसेवितां ध्यायेत् पठे सुवर्णाम्भं च सूर्यश्रीकवचं मुदा घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकाम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रैः कण्ठं पातु विभावसुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः करावब्जिकरः पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जहंगे मैं पातु मार्तण्डो गुल्फो पातु द्विषाम्पतिः पादो दिनमणिः पातु पातु मित्रो खलिं वपुः आदित्ये कवचं पुण्यं भेद्यं वज्रशनिभ्रमा सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्ये पदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् आदित्यमण्डलं स्तुतिः अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षे समाकीर्णं कदम्बकुसुमप्रियम् अस्य श्रीयादित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्गबीजं ऋणशक्तिः सोमकीलकं श्री आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरतवाहं तु मेरुं चैव प्रदक्षिणां देवासुरैर्वरेवन्ध्यं घृणीभिः परिसेवितां ध्यायेत् पठे सुवर्णाम्भं च सूर्यश्रीकवचं मुदा घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकाम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रैः कण्ठं पातु विभावसुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः करावब्जिकरः पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जहंगे मैं पातु मार्तण्डो गुल्फो पातु द्विषाम्पतिः पादो दिनमणिः पातु पातु मित्रो खलिं वपुः
आदित्ये कवचं पुण्यं भेद्यं वज्रशनिभ्रमा सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्ये पदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् आदित्यमण्डलं स्तुतिः अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षे समाकीर्णं कदम्बकुसुमप्रियम् अस्य श्रीयादित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्गबीजं ऋणशक्तिः सोमकीलकं श्री आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरतवाहं तु मेरुं चैव प्रदक्षिणां देवासुरैर्वरेवन्ध्यं घृणीभिः परिसेवितां ध्यायेत् पठे सुवर्णाम्भं च सूर्यश्रीकवचं मुदा घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकाम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रैः कण्ठं पातु विभावसुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः करावब्जिकरः पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जहंगे मैं पातु मार्तण्डो गुल्फो पातु द्विषाम्पतिः पादो दिनमणिः पातु मित्रो खलिं वपुः आदित्ये कवचं पुण्यं भेद्यं वज्रशनिभ्रमा सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्ये पदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् आदित्यमण्डलं स्तुतिः अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षे समाकीर्णं कदम्बकुसुमप्रियम् अस्य श्रीयादित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्गबीजं ऋणशक्तिः सोमकीलकं श्री आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरतवाहं तु मेरुं चैव प्रदक्षिणां देवासुरैर्वरेवन्ध्यं घृणीभिः परिसेवितां ध्यायेत् पठे सुवर्णाम्भं च सूर्यश्रीकवचं मुदा घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकाम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रैः कण्ठं पातु विभावसुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः करावब्जिकरः पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी
उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जहंगे मैं पातु मार्तंडो गुल्फो पातु द्विसाम्पतिः पादो दिनमणिः पातु मित्रो खलिं वपुः आदित्ये कवचं पुण्यं भेद्यं वज्रसनिभ्रमा सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्ये पदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् आदित्यमण्डलं स्तुतिः अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षे समाकीर्णं कदम्बकुसुमप्रियं श्री आदित्यहृदयं स्तोत्रं सम्पूर्णम्।